ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मुगिलचल्लवेणुगोपाल दत्तात्रेय नमः। ओम श्री गोपाल स्वामिने नमः। ओम श्री कृष्णाय नमः। श्री गोपाल सहस्रनाम स्तोत्रम। कैलाससगरे रम्ये गौरी प्रपच्य शङ्करं ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोके ब्रह्मविष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर आश्चर्यमिदम् अत्यन्तं जायते मम शङ्कर तत्प्राणे च महाप्राज्ञा संशयं छिन्दिमे प्रभो। श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यञ्च यत्पृच्छसि वरानने श्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्वात्मस्मस्माद्यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघमाणिक्यं तुरङ्गं च गजाधिकं ददाति स्मरणादेव महामोक्षप्रदायकम् तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये योऽसौ निरञ्जनो देवश्चित्स्वरूपी जनार्दनः संसारसागरोत्तारकारणाय नृणां सदा श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावनविहाराय गोपालं रूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् हंसां सेव्यक्षमुन्मील्य पूर्णरूपगलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः धरणीरूपिणी माता यशोदानन्दगेहिनी द्वाभ्यां प्रयाजितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरः जातो अवन्याञ्च मुदितो मुरलीवाचनेच्छया श्रिया सार्धं वचः कृत्वा ततो जातो महीतले संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वन्द्यं चिन्तयामि सनातनं गौरतेजो विनायस्तु श्यामतेजस्समर्चयेत् जपेद्वाध्यायते वापि सभेवात्पातकी शिवे सब्रह्माः सर्वासुरापि च स्वर्णस्तेयी च पञ्चमः एतद्दोषैर्विलिप्येत तेजोभेदान्महीश्वरी तस्माद्योतिरभूद्वेधा राधामाधवरूपकं तस्मादिदं महादेवी गोपालेनैव भाषितम् दुर्वाससो मुनेर्मोहो मोहे कार्तिक्यां रासमण्डले ततः पृष्ठवती राधा सन्देशं भेदमात्मनः निरञ्जनार्थमुत्पन्नं मायातीतं जगन्मयं श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारद तत्सर्वं विरला वैष्णवा सदा कलौ जानन्ति देवेशी गोपनीयं प्रयत्नतः शटाय कृपणायाधा डाम्बिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्मात् यत्नेन गोपयेत् ओमस्य श्री गोपालसहस्रनामस्तोत्रमहामन्त्रस्य श्रीनारदऋषि अनुष्टुप्छन्दः श्रीगोपालो देवता कामो बीजं मायाशक्तिः चन्द्रः कीलकं श्रीकृष्णचन्द्रभक्तिरूपफलप्राप्तये
श्रीगोपालसहस्रनामस्तोत्रजपे विनियोगः। ॐ ऐं क्लीं बीजां ह्रीं ह्रीं शक्तिः श्रीवृन्दावननिवासः कीलकं श्रीराधाप्रियं परं ब्रह्मेति मन्त्रः धर्मादिचतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। न्यासः ॐ नारद ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीगोपालदेवतायै नमः हृदये क्लीं क्लेलकायै नमः कीलकाय नमः नाभौ ह्रीं शक्तये नमः गुह्ये श्रीं कीलकाय नमः फालयोः ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इति मूलमन्त्रः। अरन्यासः ॐ क्लौं अङ्गुष्ठाभ्यां नमः ॐ क्लीं तर्जनीभ्यां नमः ॐ क्लूं मध्यमाभ्यां नमः ॐ क्लैं अनामिकाभ्यां नमः ॐ क्लौं कनिष्ठिकाभ्यां नमः ॐ क्लहः करतलकरपुरुषाभ्यां नमः हृदयादिन्यासः ॐ क्लां हृदयाय नमः ॐ क्लीं शिरसे स्वाहा ॐ क्लूं शिखायै वषट् ॐ क्लैं कवचाय हुम् ॐ क्लौं नेत्रत्रयाय वौषट् ॐ क्लहः अस्त्राय पट् मूलमन्त्रन्यासः क्लीं अङ्गुष्ठाभ्यां नमः कृष्णाय तर्जनीभ्यां नमः गोविन्दाय मध्यमाभ्यां नमः गोपीजनानामिकाभ्यां नमः वल्लभाय कनिष्ठिकाभ्यां नमः स्वाहा करतलकरपुरुषाभ्यां नमः क्लीं हृदयाय नमः कृष्णाय सरिते स्वाहा गोविन्दाय शिखायै वषट् गोपीजनकवचाय हुं वल्लभाय नेत्रत्रयाय वौषट् स्वाहा अस्त्राय पट् ध्यानम् पुल्लेन्दीवरकान्तिबिन्दुवदनं बर्हावतं सम्प्रियं बर्हावतं सप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे कस्तूरीतिलकं ललाटपलके वक्षस्थले कौस्तुभं नासाग्रे परमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठे च मुक्तावलिं गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो गुमहीपालो वेदवेदाङ्गपारगः कृष्णः कमलवक्त्राक्ष पुण्डरीकः सनातनः गोपतिर्भूपतिशास्त्रा प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालप्रतापवान् जगज्जीवो जगद्दाता जगद्भर्ता जगद्वसुः मच्छो भीमकुः वर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेशो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलो मुखलोलाक्षः पुण्डरीकसुभावः दुर्वासः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूर्वकः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रः गोवर्धनवरप्रदनन्दादि गोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामवरप्रदः आदिकर्ता महीभट्टः सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तवः मालाकार कृपाकार कोकिलस्वरभूषणः रामो नीलाम्बरो देही हली द्विविधमर्दनः सहस्रार्चपुरी भेत्ता महामारी विनाशनः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरोदरापतिरुधारधिः श्रीपति श्रीनिधि श्रीमान् श्रीपतिः श्रीमान् मापति प्रतिराजः वृन्दावति कुलं ग्रामी धाम ब्रह्मा सनातना रेवती रमणो रामः प्रियं प्रियश्चञ्चलो लोचनः रामायण शरीरश्च रामो राम श्रियपतिः सर्वरः शर्वरी सर्वत्र शुभदायकः राधा राधयी राधयिता राधयिता राधी राधाचित्तप्रबोधकः राधारतिसुकोपेतो राधामोहनतत्परः राधावशीकरो राधा हृदयाम्भोज षट्पदः राधालिङ्गनसम्मोदो
राधा नर्तन कौतुकः राधा संजात संप्रीतो राधा काम फलप्रदः बृंदापति कोकनिधिः कोकशोक विनाशनः चन्द्रपतिश्चन्द्रपतिश्चन्दकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुभवो भावी काश्यपि करुणानिधिः कोलाहलो हलो हाली हली हलधर प्रियः राधा मुखाब्जमार्ताण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बलिः नीलाम्बरो रोहिणेयो जरासन्दवधूः अमलः नागो जवाम्भो विरुदो वीरः वरदो बलि गोपदो विजयी विद्वान् विशिपिविष्टः सनातनः परशुरामवचो ग्राही वरग्राही शृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्रात जराव्याधिविघातकः द्वारकावासतत्त्वज्ञो हुताशनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरप्रभुः विभुशरासनो धन्वी गणेशो गणनायकः लक्षणो लक्ष्यो वंशविनाशकः वामनो वामनीभूतो वमनो वमनारुहः यशोदानन्दनकर्ता यमलार्जुनमुक्तिदः उलूखले महामानो दामबद्धाह्वयी शिवी भक्तानुकारी भगवान् केशवो अचलधारकः केशिहा मधुहा मोहि वृषासुरविघातकः अगासुरविघाती च पूतनामोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युर्महामुखे अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्याश्चन्द्रकोटिसुशीलतः रविकोटिप्रतीकासो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमली कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्यादिकचित्तश्च महामायी मधोत्कटः ताटकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः अलङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिदिबन्धनः खरदूषणसंहारी अचेतपुरवासवान् चन्द्रावलिपतिः कूलः केशिकंसवधो मामरः माधवो मधुहा माध्वीको माधवी विभुः मञ्जाटवी गाहमानो धेनुकारिर्दशात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्करः ऋणावर्तकृपाकारी वृषभानुसुतापतिः राधाप्राणसमो राधावदनाब्जमधूत्कटः गोपीरञ्जनदैवज्ञा लीलाकमलपूजितः क्रीडाकमलसन्तोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः कामः कामारिभक्तश्च पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुकाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः वृषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभसुरज्येष्ठो ब्रह्मा रुद्रो अहिभूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रहिः गणाश्रयो गणाध्यक्षो क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मधुरावल्लभो धुरी भ्रमरः कुन्तले कुन्ते सुतरक्षी महामनाः यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवदोद्धावो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनुजो जयः फाल्गुणसखो विराधवधकारकः रुक्मिणी प्राणनादस्य सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भावो भामको भ्रामको हरिः सरलशाश्वतो वीरो यदुवंशशिवात्मकः प्रद्युम्नो बलकर्ता च बृहत्ता दैत्यः प्रभुः महादनो महावीरो वनमाला विभूषणः
तुलसीधाम सौभाढ्यो व्यालंधर विनाशनः सूर्यो मृकण्डुश्च भास्वरो विश्वपूजितः रविस्तमोः वह्निश्च बाडभो बलबानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो बृन्दानाथो अवरोधकः प्रपञ्चे पञ्चरूपश्च लतागुल्मश्च गोमतिः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गंडकी सरयूरजः राजसस्तामसस् तामसस्ती सत्वी सर्वांगी सर्वलोचना सुधामयो अमृतमयो योगिनां वल्लभ शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुरिष्णु सती सखीपतिः वंशी वंशधरो लोको विलोको मोहनायाजनः रव रावो रवो रावो वलो वालो वलाहकः शिवो रुद्रो नलो नीलो लांगली लांगलाश्रयः पारद पावनो हंसो हंसारूढ़ो जगत्पतिः मोहिनी मोहनो मायी महामायो महासुखी वृषो वृषकपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो राजकक्षयकारकः कोमलो वारुणी राजा जलदो जलधारकः हारक सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागपणालयः कामः श्यामः सुखश्रीदः श्रीपति श्रीनिधिकृतिः हरिशरो नरो नारो नरोत्तम यशुप्रियः गोपालचित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरणाश्रयः साधुर्मधुर्विदुर्दाता त्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनी वनाध्यक्षो महावन्यो महामुनिः श्यामन्तकमणिप्राज्ञः विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धिनी वर्धनी वर्धनप्रियः वाधन्यो वर्धन्नो वर्धि वर्धिष्णस्तु सुखप्रियः वर्धितो वर्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भट्टा काम्बकुष्ठविनाशनः रुक्मिणीहरणप्रेमा प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नारायण नरो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकदारकः स्वश्रेयसं शिवं भद्रं भावुकं भवुकं शुभं शुभात्मकः शुभः शास्ता प्रशस्तो मेघनादः ब्रह्मण्यदेवो उद्धारकरणक्षमः कृष्णकमलपत्राक्ष कृष्णकमललोचन कृष्णकामी सदा कृष्ण समस्तप्रेकारकः नंदो नंदी महानंदी मादी मादनकः किली मीली हीली गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी शाकी वटः पिप्पलकः कृति म्लेच्छः कालहर्ता च यशोदा यशयेव च अच्युतः केशवो विष्णु हरिसत्यो जनार्दनः हंसो नारायणो नीलो लीनो भक्तिपरायणः जानकी वल्लभो रामो विरामो विश्वनाशनः ब्रह्मभानुर्महाभानुर्वीरभानुर्महोदधिः समुद्रोऽब्धिरकोपारः पारावारसरिपतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयोगेयो द्विजप्रियः कमलाश्वतरो रामो रामायण प्रवर्तकः दौद्यौद्दिवो दिवसो दिव्यो भव्यो भागी भयापः पार्वती भाग्यसहितो भर्ता लक्ष्मी सहायवान् विलासवान् विलासी साहसी सर्वे गर्वी गर्वितलोचनः सोरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमारिरं यमारिर्यमनो यमी याम विघातकः पांसुली पांसुली पांसुः पाण्डुरार्जुनवल्लभः ललिता चन्द्रिकामाला माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिप्रभुः मणिर्जनमणिश्चैव केदारो बदरीश्रयः बदरीवनसंप्रीतो व्यासः सत्यवती सुतः आमरारिनिहन्ता च सुधा सिन्धुविदूदयः चन्द्रो रविश्चवः शूली चक्रे चैव गदाधरः श्रीकर्ता श्रीपति श्रीधः श्रीदेवो देवकीसुतः श्रीपति पुण्डरीकाक्ष पद्मनाभो जगत्पतिः
वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायण परं धामा देवदेवो महेश्वरः चक्रपाणि कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपाल सर्वपालकः अनंतो निर्गुणो नित्यो निर्विकल्पो निरंजनः निराधारो निराकारो निराभासो निराश्रयः पुरुष प्रणवातीतो मुकुंद परमेश्वरः षडावनिः सार्वभौमो वैकुंठो भक्तवत्सलः कृष्णो दामोदर कृष्णो माधवो मधुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिव संकर्षण शंभोर्भूतनाथो दिवस्पतिः अव्यय सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीरजीमूतसन्निभः कलाक्षरेश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशपीतवास वसुदेव प्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनो विभुः पुराणपुरुषश्रेष्ठः शङ्खपाणि सुविक्रमः अनिरुद्धश्चक्रधरः शार्ङ्गपाणि चतुर्भुजः गदाधरः सुराट्यज्ञो गोविन्दो नन्दकायुधः वृन्दावनचरः शौरिर्वेणुर्वाद्यविशारदः ऋणावर्तान्तको भीमसाहसो बहुविक्रमः जगदासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पोतनारेश्वरी पितामहो गुरुसाक्षी प्रत्यगात्मा सदाशिवः अप्रमेय प्रभुप्राज्ञो अप्रत्यप्रतर्क्यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरस्यान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवसंस्तुतः श्रीराब्धिशैलोधाता लक्ष्मीवान् लक्ष्मणाग्रजः रात्रिपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रहः मन्दस्मितधनुर्गोपा गोपिका परिवेशितः उल्लारविन्दनयनश्चाणूरान्ध्रनिषूदनः इन्द्रीवरदलश्यामो बर्हि बर्हावतंसः मुरलीनिनदाह्लादो दिव्यमालाम्बरावृतः सुकपोलयुगः शुभ्रूयुगलः शूललक्षालूललाटकं कम्बुग्रीवो विशालाक्षो लक्ष्मीवांशुवांशुवांशुबलक्षणः हीनवक्षाश्चतुर्बाहुश्च चतुर्मूर्ते श्रीविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिर्बार्घणः किरीटकुण्डलधर कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितवदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिबाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसंचारी राधामन्मथवैभवः गोपनारी प्रियोदान्तो गोपी वस्त्रापहारकः शृङ्गारमूर्ति श्रीधामाधारतारको मूलकारणम् सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरसंहारी मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्यभीकरो यदुशेखरः जरासन्धकुलध्वंसी कंसारातिसुविक्रमः पुण्यश्लोककीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमण सत्यभावा जाम्बवती प्रियः मित्रविन्दानाग्नजिति लक्षणा समुपासितः सुधाकरकुले जातो अनन्तप्रभविक्रमः सर्वभौभाग्यसम्पन्नो द्वारकापट्टणस्थितः भद्रासूर्यसुतानादो लीलामांसविग्रहः सहस्रषोडशश्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यसंवेद्यो वैद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञ सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो दुरन्दरः महानुभाव कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणं सर्वकारणं गंभीर सर्वभावज्ञ सच्चिदानन्दविग्रहः विश्वक्षयनः सत्यसन्धः सत्यवाक् सत्यविक्रमः सत्यव्रतः सत्यरतः सत्यधर्मपरायणः आपन्नाट्यप्रशमनः द्रौपदीयजमानरक्षकः कन्दर्पजनकप्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणाबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यकौरवान्वयनाशनः
कौन्तेय प्रिय बंधुश्च पार्थश्चन्दनहारधिः नारसिंहो महावीरस्तंभजातो महाबलः प्रसादवरद सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरदो भावनो बलिबन्धनः गजेन्द्र वरद स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कसेनो वैनतेयरथोजयी अव्याहत बलैश्वर्य संपन्न पूर्णमानसः योगीश्वरेश्वर साक्षी क्षेत्रज्ञो ज्ञानदायकः योगवृत् पंकजावासो योगमाया समन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्ना मार्गसञ्चारी देहस्यान्तर संस्थितः देहेन्द्रिय मनः प्राणा साक्षी चेतः प्रसादकः सूक्ष्म सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्त कुंडली समुपाश्रितः ब्रह्मण्य सर्वधर्मज्ञ शांतोदांतो गतक्रमः श्रीनिवास सदानंदो विषमोचे महाप्रभु सहस्रजेश पुरुष सहस्राक्ष सहस्रपात् समस्त भुवनाधारः समस्त प्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभ नित्योत्सवो नित्यसौख्यो नित्य श्री नित्य मंगलम योगाचितो जगन्नाथ श्री वैकुंठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमल शांत विग्रह गोपांगनावृतो अनंतो वृंदावन समाश्रयाः वेणुनादरतश्रेष्ठो देवानां हितकारकः जलक्रीडा समासक्तो नवनीतस्य तस्करः गोपालकाबिनीजारश्चोरजारशिखामणिः परञ्ज्योति पराकाश पराभास परिस्फुटः अष्टादशाक्षरो मंत्रो व्यापको लोकपावनः सप्तकोटि महामंत्र शेखरो देवशेखरः विज्ञान ज्ञान संधानस्तेजोराशे जगत्पतिः भक्तलोक प्रसन्नात्मा भक्त मंदार विग्रहः भक्त दारिद्र्य शमनो भक्तानां प्रीतिदायकः भक्ताधीनमना पूज्यो भक्तलोक शिवशंकरः भक्ताभीष्टप्रद सर्वभक्तौ भक्तादौघनिकृन्तकः अपार करुणा सिन्धुर्भगवान् भक्ततत्परः इति श्रीराधिकानाथनाम्नां साहस्रमीरितं स्मरणात् पापराशीनां खण्डनं मृत्युनाशनं वैष्णवानां प्रियकरं महादारिद्र्यनाशनं ब्रह्महत्यासुरापानं परश्रीगमनं तथा परद्रव्यापहरणं परद्वेषसमन्वितं मानसं वाचिकं कायं यत्पापं पापसम्भवं सहस्रनाम पठनात् सर्वे नश्यन्ति तत्क्षणात् महादारिद्र्ययुक्तो वै वैष्णवो विष्णुभक्तिमान् कार्तिक्यां यः पठेद्रात्रौ शतमस्तोत्रं क्रमात् पीताम्बरधरो धीमान् सुगन्धी पुष्पचन्दनैः पुस्तकं पूजयित्वा च नैवेद्यादिभिरेव च राधाध्यानाङ्कितो धीरो वनमाला विभूषितः शतमस्तोत्रं देवी पठेन्नाम सहस्रकं चैत्रे कृष्णे च शुक्ले च कुहू संक्रांतिवासरे पाठितव्यं प्रयत्नेन त्रैलोक्यं मोहेक्षणात् तुलसीमालया युक्तो वैष्णवो भक्तितत्परः रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः पठेन्नाम सहस्रं च ततः सिद्धेः प्रजायते महानिशायां सततं वैष्णवो यः पठेत् सदा देशान्तर्गता लक्ष्मीः समायाति न संशयः त्रैलोक्ये तु महादेवी सुन्दर्यः काममोहिता मुग्धा स्वयं समायान्ति वैष्णवं च भजन्ति ताः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गर्भिणी जनयेत् पुत्रं कन्या विन्दति सत्पतिं राजानो वशतां यान्ति किं पुनः क्षुद्रमानुषा सहस्रनाम श्रवणात् पठनात् पूजनात् प्रिये धारणा सर्वमाप्नोति वैष्णवो नात्र संशयः वंशीवटे चान्यवटे सतसा पिप्पलके धवा कदम्बपादपतले श्रीगोपालस्य सन्निधौ यः पठेद् वैष्णवो नित्यं स याति हरिमन्दिरं कृष्णेनोक्तं राधिकायै तया प्रोक्तं पुरा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितं मया तव परपरारोहे प्रोक्तमेतत्सु दुर्लभं गोपनीयं प्रयत्नेन न प्रकाश्यं कदाचन छटाय पापिने चैव लम्बटाय विशेषतः न दातव्यं कदाचन देयं शान्ताय शिष्याय विष्णुभक्तिरताय च गोदान ब्रह्म यज्ञादेर्वाजपेय शतस्य च अश्वमेध सहस्रस्य फलं पाठे भवेत् ध्रुवं
మోహనం స్తంభనం చైవ మారణోచ్చాటనాదికం యద్యద్వాంఛతి చిత్తేన తత్తత్ ప్రాప్నోతి వైష్ణవః ఏకాదశ్యాం నరస్నాత సుగంధద్రవ్యతైలకై ఆహారం బ్రహ్మణే దత్వా దక్షిణాం స్వర్ణభూషణం తతః ప్రారంభకర్తాసౌ సర్వం ప్రాప్నోతి మానవః శతావృత్తం సహస్రం చ యః పఠేద్ వైష్ణవో జనః శ్రీ బృందావనచంద్రస్య ప్రసాదత్ సర్వమాప్నుయాత్ యద్గృహే పుస్తకం దేవీ పూజితం చైవ తిష్టతి నమారీ న చ దుర్భిక్షం నోపసర్గా భయం క్వచిత్ సర్పాదిభూతయక్షాద్య నశ్యంతే నాత్ర సంశయః శ్రీగోపాలో మహాదేవి వసేస్తస్య గృహే సదా యద్గృహే చ సహస్రం చ నామ్నాం తిష్టతి పూజితం ఇతి సమ్మోహనతంత్రే హరగౌరీ సంవాదే శ్రీగోపాల సహస్రనామ స్తోత్రం సంపూర్ణం. లోకా సమస్తా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి. స్వస్తి. ఈ సహస్రనామ స్తోత్రాన్ని ఎవరైతే వింటారో వారికి ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది. ఏ కోరిక కలుగుతుంది అనుకుంటే ఆ కోరిక తీరుతుంది. తీరని కోరికనేదే లేదు. భయం తీరుతుంది, శత్రుపీడ నివృత్తి అవుతుంది. ఎటువంటి సమస్యలున్నా కూడా సమస్యలన్నీ తీరిపోతాయి. ఈ స్తోత్రాన్ని చదివిన విన్న ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుందని ఉవాచ. కాబట్టి ప్రతివారు ఉదయం, మధ్యాహ్నం, సాయంత్రం వారికి ఎప్పుడైతే వీలు పడుతుందో అప్పుడు ఈ స్తోత్రాన్ని విన్నట్లయితే వారికి సర్వం వారి కరతామలకమవుతుంది. శుభం భూయాత్.